त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलमर्तासि त्वमेव सर्वं कल्पितं ब्रह्मासि त्वं साक्षादात्मासि नित्यं ऋतं वच्मि सत्यं वच्मि अवत्वं माम् अववक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानोजानमवशिष्यम् अवपश्चात्तात् अवपुरस्तात् अवोत्तरात्तात् अवदक्षिणात्तात् अवचोर्ध्वात्तात् अवाद्धरात्तात् सर्वतो मां पाहि पाहि समन्तात् तं वाङ्मयस्तं चिन्मयः तमानन्दमयस्तं ब्रह्ममयः तं सच्चिदानन्दान्तदेवसे तं प्रत्यक्षं ब्रह्मासे तं ज्ञानमयो विज्ञानमयोसे सर्वं जगदिदं तत्तो जायते सर्वं जगदिदं तत्तस्तिष्ठति सर्वं जगदिदं तैलयमेष्यति सर्वं जगदिदं तैः प्रत्येति तञ्चत्वारि वाक्पदानि तं गुणत्रयातीतः तमवस्थात्रयातीतः तं देहत्रयातीतः तं कालत्रयातीतः तं मूलाधारस्थितोऽसि नित्यं तं शक्तित्रयात्मकः योगिनो ध्यायन्ति नित्यं तं ब्रह्मास्तं विष्णुस्तं रुद्रस्तं इन्द्रस्तं अग्निस्तं वायुस्तं सूर्यस्तं चन्द्रमास्तं ब्रह्मभूर्भुवस्वरूपं गणादीन् पूर्ववत्यात् वर्णादीन् सदनन्तरम् अनुस्वारः परतरः अर्धेन्दुलसितं हारेण रुद्धम् एतत्तव मनुष्यरूपं नकारपूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारश्चान्त्यरूपम् बिन्दुरुत्तररूपं नादसन्धानं संहिता सन्देः सैषा गणेशविद्या गणकरिषे निश्रुतगायत्री छन्दः श्रीमहागणपतिर्देवता ॐ गणपतये नमः एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात् एकदन्तं चतुर्हस्तं पाशमङ्कुशधारणं तदञ्च वरदं हस्तैर्विभ्राणमूसकध्वजम् रक्तल्लंबोदरं सुप्रकरणकं रक्तभासतं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः पूजितं भक्तानुकम्पिनं देवं जगत्कारणमुच्यतम् आविर्भूतं च सृष्ट्यादो प्रकृते पुरुषः एवं ध्यायति यो नित्यं स योगी योगिनां वरः नमो प्रातपतये नमो गणपतये नमः प्रमदपतये नमस्ते अस्तु लंबोदराय एकदन्ताय विघ्नविनाशिने शिवसुताय श्रीवरदमूर्तये नमः महागणाधिपतये नमः पाभिषेकस्नानं समर्पयामि पाभिषेकस्नानान्ते शुद्धोदकस्नानं